देवाजिगलमतनमता वसन्तोष्यासीद्याजं ग्रीगलदवः सर्दभिः सप्तास्यासन बृहस्त सप्तसमितः कृताः देवाजिगलतनमानामबुधन्पुरखं वसुम्मं जग्नेन जग्नमयजन्तदेवास्तानि धर्माणि प्रथमन्यासन्नादेहनाकं महिमानः सजन्तजतपुरवे साध्याः सन्ति देवाः ॐ अद्भ्यासम्पृतः पृथिव्यैरसा विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदद्रूपमेति तन्मृतस्य देवतमाजानं ग्रीवेदाहमेदं पुरखं महान्तमादित्य वर्णं तमसा परस्तात् तमेव भवति त्वामृतमेति नान्यपन्था विदधेयनाय प्रजाप्तिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनि प्रसन्त धीरा तस्मिन् पूर्णानि विश्वाजो देवेभ्यः याति विदुजीवो जो देवानां पुरोहितो पूर्वो जो देवेभ्यो जातो नमो रुजाय ब्राह्मणे रुजं ब्राह्मं जनयन्तो देवाग्रे तद्गुरुनस्तैवं ब्राह्मणो विदात स देवासनवसे श्रेष्यते लक्ष्मीश्च प्रयां बहोरात्रि पार्श्वेन छत्राणि रूपमस्विनौ व्यातम् इगं घाळा मम्मै घाळा सर्वलोकं मै घाळ